वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयनं स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं
यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयन स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्। ॐ वशीकृतानयन स्थूलरोमणे दुष्टो ददासि भगवते नीलग्रहे रविपुत्रं यज्ञसञ्चय च मार्मताम्। ॐ नमो त्र्यंबकं निरञ्जनम् आपो भवन्तु पीतये सूर्यपुत्रस्य शनिश्चराय धनं देहि च मार्मताम्।